18th दशकं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेननामा यद्दोष व्यथितमतिः स राजवर्यः त्वत्पादे विहितमना वनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराध्यैः उपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसा भूचक्रे तव यजनान्ययं न्यरोत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दा वचनपरो मुनीश्वरैः तैः शापाग्नौ शलभदशाम् अनाहिवेनः तन्नाशात् खलजन भीरुकैः मुनीन्द्रैः तन्मात्राचिर परिरक्षिते तदङ्गे त्यक्ताघे परिमथितात् अथ ऊरुदण्डात् दोर्दण्डे परिमथिते त्वम् आविरासेः विख्यातः प्रथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभावि भूरि वीर्यः वेनार्त्या कबलितसम्पतं धरित्रीम् आक्रान्तं निजधनुषा समाम् अकार्षेः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीनि अभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूम् अदूदुहः त्वम् आत्मानं यजति मखैः त्वयि त्रिधाम आरब्धे शततमवाजिमेध यागे स्पर्धालुः शतमख येत्य नीचवेषो हृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुम् ऐक्षताः स्वयं स्वं तद्दत्तं वरम् उपलभ्य भक्तिम् एकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसा ऐक्षिष्ठाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयम् अगमो वनान्तसेवी तत्तादृक् पृथुः पुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् 19th दशकं प्रथोस्तु नप्ता प्रथु धर्मकर्मठः प्राचीनबर्हिः युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुता अजीजनत् त्वत्
करुणाङ्कुरानिव पितुः शिश्रिक्षा निरतस्य शासनात् भवत्तपस्या निरता दशापि ते पयोनिधिं पश्चिमम् एत्य तत्तटे मनोहरं ददृशुः सरोवरम् तदा भवत्तीर्थम् इदं समागतो भवो भवत्सेवक दर्शनादृतः प्रकाशम् आसाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्तव स्तवं जपन्तस्तं यमी जलान्तरे भवन्तम् आसेविषतायुतं समाः भवत् सुखास्वाद रसादमीश्विया बभूव कालो ध्रुववल्न शीघ्रता तपोभिः येषाम् अतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवतात्मतां ययौ कृपाबलेनैव ततः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिशक्रादिवरायुधं शुभिः भुजाभिः अष्टाभिः उदञ्चितद्युतिः प्रचेतसां तावत् अयाचताम् अपि त्वमेव कारुण्यभरात् वरानदाः भवत् विचिन्तापि शिवाय देहिनां भवत् वसौ रुद्रनुतिः च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाश्च मां प्रयास्यथेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधादहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयाम् अवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षञ्च सुतं कृताध्वराः प्रचेतसो नारद लब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीश वातालय नाथ पाहि माम्।